शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयतिरतच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र सर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं। श्रीमद्भागवते महामुनिकृते किं पापरैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषभिक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबद भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुगाव पुत्रेदि तन्मयतयोतरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकमध्यात्ममतितीर्षदां तमोदं संसारिणां करुणयाः पुराणगुह्यं ते व्याससूरं गुरुमुनीनां मूगं करोति वाचालं पङ्गुं लघयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्रमरुदत्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरसुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम। भूतैर्महद्भिर्य इमा पुरो विभुः निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् भजांसि मे। अध नवमोऽध्यायः। श्रीशुक उवाच अध कस्यचित् विजवरस्याङ्गिरः प्रवरस्य शमदत्तपः स्वाध्यायाध्ययन त्यागसन्तोषतिदीक्षा प्रश्रय विद्या अनसूयात्मज्ञानानन्दयुक्तस्य आत्मसदृशश्रुतशीलाचाररूपौदार्यगुण नव सोदर्या अङ्गजा बभुवुर्मिथुनं च यवीयस्यां भार्यायां यस्तु तत्र पुमांस्तं परमभागवतं राजर्षिप्रवरं भरतमुत्सृष्टमृगशरीरं चरमशरीरेण विप्रत्वं गतमाहुः तत्रापि स्वजनसंगाच वृषमुद्विजमानो भगवतः कर्मबन्धविद्वंसन श्रवणस्मरण गुणविवरण चरणारविन्दयुगलं मनसा विदधदात्मनः प्रतिघातमाशङ्गमानो भगवदनुग्रहेणानुस्मृत स्वपूर्वजन्मावलिम् आत्मानमुत्तम जडान्धबधिरस्वरूपेण दर्शयामास लोकस्य तस्याभिह वा आत्मजस्य विप्रपुत्र स्नेहानुबद्धमना आसमावर्तनात् संस्कारान् यदोपदेशं विददान उपनीतस्य च पुनः शौच आचमनादीन् कर्म नियमान् अनभिप्रेतानपि समशिक्ष अनुशिष्टेन हि भाव्यं पितुपुत्रेणेति स चाभित्तदु ह पितृसन्निधावेव सध्रीचीनम् इव स्म करोति छन्दांस्यध्यापयिष्यन् सह व्याहृतिभिः सप्रणव शिरस्त्रिपदीं सावित्रीं ग्रैष्म वासन्ती कान्मान अधीयानम् अप्यसमवेतरूपं ग्राहयामास एवं स्वदनुज आत्मन् अनुरागावेशितचित्तः शौचाध्ययनव्रत नियमगुर्वन लशुश्रूषणाद्यौ पकुवाणक कर्माण्यनभियुक्तान्यपि समनुशिष्टेन भाव्य नित्यसदाग्रहः पुत्रमनुशास्य स्वयं तावल् अनधिगतमनोरथः कालेन अप्रमत्तेन स्वयं गृह एव प्रमत्त उपसंहृतः अदयवीयसी द्विजसदी स्वर्गर्भजातं मिथुनं सपत्न्या उपन्यस्य स्वयमनुसंस्थया पदिलोकमगात् पितर्युपरते भ्रातर एनमतत्प्रभाव विदस्त्रय्यां विद्यायामेव पर्यवसितमतयो न परविद्यायां जडमतिरिति भ्रातुरनुशासननिर्बन्धान्यवृत्सन्त
स च प्राकृतैर्द्विपदपशुभिरुन्मत्तजडबधिरेत्यभिभाष्यमानो यदा तदनुरूपाणि प्रभाषते कर्माणि च स कार्यमाणः प्रेचया करोति विष्टिदो वेदनतो वा याञ्जया यादृच्छया वोपसादितमल्पं बहुमृष्टं कदनं व आभ्यवहरति परं नेन्द्रियप्रीतिनिमित्तं नित्यनिवृत्तनिमित्त स्वसिद्धविशुद्धानुभवनानन्द स्वात्मालाभादिगम सुखदुःखयोर्द्वन्द्वनिमित्तयोरसंभवित देहाभिमानक शीतोष्णवादवर्षेषु वृष इव अनावृताङ्गपीनसंहनाङ्ग सदिण्ड सविशेषण समुर्दन अमज्जन रजसा महामणिरिव अनभिव्यक्त ब्रह्मवर्चस कुपटावृत कडिरुपवीते उरुमशिना द्विजातिरिति ब्रह्मबन्धुरिति संज्ञया अञ्जन जनावमतो विचचार यदा तु परत आहारं कर्म वेदनद ईहमान स्वभ्रातृभिरपि केदारकर्मणि निरूपितस्तदपि करोति किन्तु न समं विषमं न्यूनमधिकमिति वेदकणपिण्या कफलीकरणकुष्माल कुष्माशस्थालीपुरीशादि अनि अपि अमृतवद् अभ्यवहरति अद कदाचित् कश्चित् वृषलपतिर्भद्रकाल्यै पुरुषपशुमालभदापत्यकामका तस्य कदैव मुक्तस्य पशोपदवीं तदनुचरा परिधावन्तो निशीथसमये तमसावृताम् याम् अनधिगत पशव आकस्मिकेन विधिना केदारान् वीरासनेन मृगवराहादिभ्यः संरक्षमाणमङ्गिरप्रवरसुदमवश्यन् अदद एनमनवद्य लक्ष्मणम् अवमृश्य भर्तृकर्म निष्पत्तिं मन्यमाना बद्ध्वार शनया चण्डिका गृहम् उपनिन्युर्मुदा विकसितवदनाः अदप्पणयस्तं स्वविधिन अभिषिच्याहतेन वाससाचाद्यभूषणलेप स्रक्तिलकादिभिरुपस्कृतं भुक्तवन्तं धूपदीप माल्यजार्ग गिसलय अङ्गुर फलोपहारोपेतया वैशस संस्थया महता गीतस्तुति मृदङ्गपणवघोषेण च पुरुषपशुं भद्रकाल्या पुरद उपवेशयामासुः अद वृषलराजपणि पुरुषशोरर् असृगासवेन देवीं भद्रकाळीं यक्ष्यमाणस्तदभिमन्त्रिगम् अस्मितकराळनिशितम् उपदादते इति तेषां वृषलानां रजस्तमप्रकृतीनां धन मदर अज उस्तिक्तमानसां भगवत्कलावीरकुलं कदर्तिकृतोत्पतेन स्वैरं विहरतां हिंसाविकाराणां कर्मातिदारुणं यद्ब्रह्मभूतस्य साक्षात् ब्रह्मर्षिसुतस्य निर्वैरस्य सर्वभूतसुहृद सूनायाम् अपि अनुनम् अतलाम्बनं तद् उपलभ्य ब्रह्मतेजस अधिदुर्विषहेण धनुह्यमानेन वपुषा सहस्स उच्चचाड सैव देवी भद्रकाली वृषम् अमर्षरोषावेश रभस विलसित विटपकुटिलदंष्ट्रारुणे क्षणा आडोपा अधिभयानकवदना हन्तु कामेवदं महाट्टहासम् अधिसंरम्भेण विमुञ्जन्ति तद उत्पत्य पापीयसां दुष्टानां तेनैवासिना विवृक्णशीर्ष्णां गलात् स्रवन्तम् असृगासवम् अत्युक्षणं सखगणेन निपीयादिपानमदविह्वलम् उच्चैस्तरां स्वपार्षदैः सह जगौ ननर्त च विजहार च शिरकन्दुकलीलया एवमेव खलु महदभिचारादिक्रमकार्ष्णनेनात्मने फलति दवा एतद्विष्णुदत्त महद् अद्भुतं यद् असम्भ्रम स्वशिरचेदन आपिते तेऽपि विमुक्तदेहि आत्मभावः सुदृढहृदय ग्रन्थीनां सर्वसत्त्वसुहृदात्मनां निर्वैराणां साक्षात् उद्भवतना अतिमाशारी वरायुधन अप्रमत्तेन तैस्तैर्भावै परिरक्ष्यमाणानां तत्पादमूलं
अकुतद्धिजयम् उपसृतानां भागवतपरमहंसानाम् इति श्रीमद्भागवते महापुराणे पञ्चमस्कन्धे जडभरतचरिते नवमोऽध्यायः। श्रीहरे नमः, श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। थैंक यू।